ఏదాగలే అంత ఆన్ చేస్తాను ओम श्री गुरुभ्यो नमः। श्री महागणाधिपतये नमः। श्री महालक्ष्मी सरस्वती नमः। श्रीमात्रे नमः। हरि ओम। ओम आगमाभ्यां देवानां गमनाभ्यां राक्षसां कंठारावं कुर्म्यादो देवाफलाञ्चनविकण्ठानां कृपाः। ओम देवीं वाचमजनयन्त देवास्तां स्वरूपाः पशवो वदन्ते स्थानो मन्त्रेशमुज्जन्तहानाभ्येर्वागस्मानो पसस्ततयो निश्चिवनामरूपाभ्यां या देवी सर्वमङ्गलाः त्रयोसां सृणां सर्वतो जयमङ्गलम्। ॐ शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजप्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे तदेव रत्नं तदेव तारापरं चतुर्भुदेव लक्ष्मीपदे देवीं स्मरामि यत्र योगी स कृष्णो यत्र पार्थो रुद्रः तत्र स्त्रिजोर्भवद्रिवानीत्रमः स्मृते सकलकल्याणभाजनं यत्र जयते पुरुषस्तभजं नित्यं सर्वदा कार्येषु सर्वदा नास्ति देशमङ्गलम् येषामद्दिस्तो भगवान् मङ्गलायतनं हरि लाभस्तेषां जयस्तेषां तस्तेषां परावः येषामिन्द्रस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वर्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। ओम श्री लक्ष्मी नारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सचीपुरन्दराभ्यां नमः। अरुन्धती वसिष्ठाभ्यां नमः। श्री सीतारामभ्यां नमः। श्री गौरी शंकरदेवताभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः। ओम गणानान्त्वा गणपतिं ववामहे कविं कवीनामुपमस्तमस्तमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्वरान् शृण्वन्नोतिभिश्रीरसानमयमुहूर्तशुभमुहूर्तमस्तु। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वदा कार्येषु सर्वदा। श्री महागणाधिपतये नमः। ओम आपोज्योतिरसो ब्रह्मा भूर्भुवस्सवरो ममोपात्तादु दक्षिणद्वारा श्री परमेश्वरः मुद्दिश्यः। श्री परमेश्वरः प्रियतीर्थं शुभाभ्यां शोभने मुहूर्ते श्री महाविष्णोराज्ञया सा प्रवर्तमानस्यः अद्य ब्रह्मणः द्वितीयार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योः मध्यप्रदेशे श्री गंगा गौरी शंकर देवालये श्री महागणपति देवालये श्री पार्वती देवी देवालये श्री नागेंद्र स्वामी देवालये श्री हनुमत् समेतः सीताराम स्वामी देवालये आलय प्रांगण समस्त देवता ब्राह्मणः गुरुचरणः भगवत्सन्निधौ अस्य वर्तमान व्यवहारिका स्वस्ति श्री चांद्रवाणिन श्री विश्वावसुनाम संवत्सरे दक्षिणायने कार्तिक मासे शुक्लपक्षे शरदृतौ षष्ठीयां वासराणां वासरस्तुः इंदुवासरः शुभवासरे मूला नक्षत्रे शुभ नक्षत्रे शुभकरणे प्रातःकाल समये शुभ समय शुभ एवं विशेषण विशिष्टायां शुभतिथौ श्रीमान् शिवतः गोत्रोद्भवस्यः नागल गोत्रोद्भवस्यः कर्णी महिधरनामधेयस्यः पद्मजनामधेयस्यः पृथ्वीनामधेयस्यः माधवीनामधेयस्यः सहकुटुम्बस्यः त्रिशक्रगोत्रोद्भवस्यः पिण्डगणेश्वरनामधेयस्यः बालत्रिपुरसुन्दरदेवीनामधेयस्यः सहकुटुम्बस्यः पडेसरगोत्रोद्भवस्यः कलवसुब्बारानामधेयस्यः विजयलक्ष्मीनामधेयस्यः गणेशवानामधेयस्यः गौतमबाबुनामधेयस्यः नागेश्वरनामधेयस्यः नन्वीनामधेयस्यः अखिलादौजन्यनामधेयस्यः गौतमीनामधेयस्यः गंगाधरदिलीपनामधेयस्यः अक्किशेट्टिनामधेयस्यः इन्द्रावतीनामधेयस्यः आञ्जनेयनामधेयस्यः शारदानामधेयस्यः मणिकण्ठनामधेयस्यः सहकुटुम्बस्यः
पुट्नोळगोत्रोद्भवस्य मोक्षविकिरणनामदेशः मंगमनामदेशः मल्लारेड्डिनामदेशः अन्नपूर्णनामदेशः कोटिनामदेशः विजयनामदेशः इष्टारेड्डिनामदेशः मंगादेवीनामदेशः श्रीनिवासरेड्डिनामदेशः पद्मावतीनामदेशः चिरंजीवी देवरेड्डिनामदेशः चिन्मलारेड्डिनामदेशः सुनीतानामदेशः सोमल पुलारेड्डिनामदेशः मल्लेश्वरनामदेशः काकुलूरि सुब्बारेड्डिनामदेशः विजयलक्ष्मीनामदेशः सहगुणपस्य शनकपुरगोत्रोद्भवस्य चलपिंडि वेंकटेश्वरनामदेशः लक्ष्मणनामदेशः मट्टय्यनामदेशः नागलक्ष्मीनामदेशः राकेशनामदेशः राजेश्वरनामदेशः सुरेशकुमारनामदेशः सावित्रीनामदेशः चिरंजीव स्नेहाशनामदेशः मनोत्तनामदेशः सहगुणपस्य पडिगिसरगोत्रोद्भवस्य कलवल पेत्सुब्बारानामदेशः कृष्णकुमारनामदेशः जानीग्रामनामदेशः दुर्गाभवानीनामदेशः मानसलक्ष्मीनामदेशः शरणनामदेशः द्रौलेशनामदेशः वेंकटसुब्रह्मण्यनामदेशः कुसुमकुमारनामदेशः चिरंजीव मोहनेशनामदेशः निखिलेशनामदेशः सहगुणपस्य नूरेण्डगोत्रोद्भवस्य मुळेण्ड नरपरेड्डिनामदेशः ज्योतिनामदेशः चैतन्यनामदेशः विष्णुवर्धननामदेशः सहगुणपस्य विलिसट्टगोत्रोद्भवस्य पेण्डल वेंकटरामनामदेशः सुभरत्ननामदेशः श्रीनिवासनामदेशः स्रवन्तिनामदेशः चिरंजीव पवित्र श्री लक्ष्मी गायत्री नामदेशः जयवीर नंदन नामदेशः सहगुणपस्य कृतरामगोत्रोद्भवस्य गोपिरेड्डी मल्लारेड्डी नामदेशः नागलक्ष्मी नामदेशः चिरंजीव वेंकट भार्गवरेड्डी नामदेशः शर्वाणी नामदेशः सहगुणपस्य आत्रेय गोत्रोद्भवस्य वेंकटपुरी श्रीनिवास नामदेशः मनोज कुमार नामदेशः सुभारेड्डी नामदेशः यशवंत नामदेशः सहगुणपस्य बलिसट्ट गोत्रोद्भवस्य मंडल वेंकटरत्न नामदेशः नरसिंहमूर्ति नामदेशः श्रीश नामदेशः चिरंजीव साईराम नामदेशः साई काव्य नामदेशः सहगुणपस्य विभवल गोत्रोद्भवस्य चिरंजीव కొండారెడ్డి नामदेशः सावित्री नामदेशः चिरंजीव वेंकटेश्वरेश्वर नामदेशः वेंकटनरसिंह नामदेशः श्री लक्ष्मी वेंकटरमण पट्मेजर्स ग्रुप ऑफ इंडस्ट्रीज व्यापार नामदेशः सहगुणपस्य पसरेड्डी गोत्रोद्भवस्य इंदूरी तिरुपति नामदेशः नागेंद्र नामदेशः प्रशांत रेड्डी नामदेशः पद्मावती नामदेशः चिरंजीव दीक्षित रेड्डी नामदेशः सहगुणपस्य पडिगिसर गोत्रोद्भवस्य कलवल रामकुटेश्वर नामदेशः मंगम नामदेशः मणिकंठ नामदेशः ऊर्व नामदेशः चिरंजीव नित्यश्री नामदेशः गीतिकाश्री नामदेशः श्री लक्ष्मी रामांजनेय ब्रोकर्स व्यापार नामदेशः वेंकट हनुमान गार्डन ट्रेडर्स व्यापार नामदेशः सहगुणपस्य निरकाल गोत्रोद्भवस्य देवति सत्यनारायण नामदेशः शुभम नामदेशः वीर वेंकट नागब्रह्मन नामदेशः गौतमी नामदेशः सहगुणपस्य श्रीसट्ट गोत्रोद्भवस्य मोडबोल ईश्वरी नामदेशः मोडबोल वेंकटनारायण नामदेशः नागवाणी नामदेशः चंद्रपद्मवरिष्ठ नामदेशः लोकेश गुप्ता नामदेशः सहगुणपस्य सूर्यकला गोत्रोद्भवस्य कालंगी राज्यलक्ष्मी नामदेशः सुरेश कुमार नामदेशः लक्ष्मी कल्याणी नामदेशः चिरंजीव नागलक्ष्मी नामदेशः नागचैतन्य नामदेशः सहगुणपस्य वेराड गोत्रोद्भवस्य अन्नारेड्डी चनकगिरि नामदेशः वेंकट लक्ष्मण नामदेशः रामसुब्बारेड्डी नामदेशः लक्ष्मी सिंधु नामदेशः चिरंजीव गगन नामदेशः सहगुणपस्य मल्लवल गोत्रोद्भवस्य मंडी కొండ नामदेशः रमण नामदेशः अंजी नामदेशः वेंकटेश बाबू नामदेशः सहगुणपस्य पट्टण गोत्रोद्भवस्य कटार श्रील नामदेशः नागेंद्र नामदेशः चिरंजीव धनुष नामदेशः अक्षर गोत्रोद्भवस्य ऊर्मिणी वेंकटेश्वर नामदेशः लिंगम नामदेशः महेश नामदेशः रम्या नामदेशः चिरंजीव रोहित नामदेशः मंडित नामदेशः रमेश नामदेशः काव्य नामदेशः चिरंजीव ऋषिवर्धन नामदेशः मोक्षद साई नामदेशः सहगुणपस्य कोलार गोत्रोद्भवस्य भूलक्ष्मी नामदेशः वेंकट मोहन कृष्ण नामदेशः भवानी नामदेशः वेलूरी नरसिंह नामदेशः सहगुणपस्य मेघावत बालकृष्ण नायक नामदेशः लक्ष्मीभाई नामदेशः चिरंजीव लीलाकिरण नायक नामदेशः सुमतीभाई नामदेशः मेघावत दाविद नायक नामदेशः लक्ष्मीभाई नामदेशः सहगुणपस्य केळावत गोत्रोद्भवस्य ओडावत मंगल नायक नामदेशः सोमीभाई नामदेशः चिरंजीव मधुनायक नामदेशः सहगुणपस्य अमार गोत्रोद्भवस्य जनपद सीताभाई नामदेशः कुमारस्य श्रीनायक नामदेशः देवाई नामदेशः सोमशेखर नायक नामदेशः कार्तिक नायक नामदेशः सहगुणपस्य रेचल गोत्रोद्भवस्य सिद्धिवती वेंकटेश वेंकट लोकेश नामदेशः सत्यवती नामदेशः लक्ष्मी शर्माणी नामदेशः ललिता श्रीहरि नामदेशः सहगुणपस्य अलिचल गोत्रोद्भवस्य पट्टवली कृष्णमोहन नामदेशः लक्ष्मी नामदेशः प्रेमसागर नामदेशः चरवतराव नामदेशः लक्ष्मण नामदेशः सहगुणपस्य विलिसट्ट गोत्रोद्भवस्य श्री महालक्ष्मी मर्चेंट व्यापार नामदेशः पेंडार वेंकटराव नामदेशः रत्नावली नामदेशः चिरंजीव साई वेंकट नामदेशः हारिका नामदेशः सहगुणपस्य निलगोड गोत्रोद्भवस्य ताडिपति तुलसीपाराव नामदेशः कोडेश्वर नामदेशः नागांजनेय नामदेशः नागलक्ष्मी नामदेशः चिरंजीव यशविन संगना नामदेशः सहगुणपस्य पवार गोत्रोद्भवस्य वागडावत बद्दुनायक नामदेशः चिरकाभाई नामदेशः
श्रीनायक नामदेस्य भागीभाई नामदेस्य ब्रह्मम नायक नामदेस्य पद्मश्री भाई नामदेस्य चिरंजीव शिवप्रभु भाई नामदेस्य अक्षिता भाई नामदेस्य महेश नायक नामदेस्य सहकुटुंबस्य मिगावत गोत्रोद्भवस्य भूक्य चनवाक्य नायक नामदेस्य लक्ष्मी भाई नामदेस्य चिरंजीव वाक्य नायक नामदेस्य आंजनेय नायक नामदेस्य सहकुटुंबस्य अमार गोत्रोद्भवस्य जनपद गोविंद नायक नामदेस्य लक्ष्मी भाई नामदेस्य सुरेश नायक नामदेस्य अंजनी भाई नामदेस्य हर्षवर्धन नायक नामदेस्य प्रवीण नायक नामदेस्य कृष्ण नायक नामदेस्य सहकुटुंबस्य अक्षंद्र गोत्रोद्भवस्य उदुविनि सिद्धय नामदेस्य सुपय नामदेस्य सुपम नामदेस्य नागेश्वर नामदेस्य अंजम नामदेस्य श्रीनिवास नामदेस्य श्रीलेख नामदेस्य पूजित नामदेस्य सहकुटुंबस्य मुनिराज गोत्रोद्भवस्य बलचंड रघुराम नामदेस्य वेंकट पद्मज नामदेस्य चिरंजीव वर्षित नामदेस्य वेंकट साईनाथ नामदेस्य पूज्य श्री वेंकट साई स्टील श्रीराम नामदेस्य सहकुटुंबस्य नवगौड़ गोत्रोद्भवस्य बारिणि चंद्रशांति नामदेस्य अंजम नामदेस्य अंजरेड्डी नामदेस्य हनुमंतरेड्डी नामदेस्य वेंकट रामरेड्डी नामदेस्य सहकुटुंबस्य श्रीचक्र गोत्रोद्भवस्य मौडगोत्र येगै नामदेस्य वेंकट सुब्बम नामदेस्य वेंकट कोटेश्वर नामदेस्य वेंकट रमादेवी नामदेस्य चिरंजीव सौम्य गायत्री नामदेस्य हर्ष सुहित नामदेस्य गायत्री आयुष व्यापार नामदेस्य सहकुटुंबस्य जीवन गोत्रोद्भवस्य भूक्य हरिनायक नामदेस्य लक्ष्मी भाई नामदेस्य चिरंजीव वीरसिंह मल्लेश नामदेस्य दशी भाई नामदेस्य सहकुटुंबस्य मत्स्य गोत्रोद्भवस्य नेनावत रामबाबू नायक नामदेस्य कोडेश्वरी भाई नामदेस्य चिरंजीव गोवर्धन नायक नामदेस्य निरंजन नायक नामदेस्य रामचरण नायक नामदेस्य सहकुटुंबस्य पर्वगौड़ गोत्रोद्भवस्य बारी नागिनी नामदेस्य मल्लेश नामदेस्य रामांजलि नामदेस्य मौलिका नामदेस्य नितीश नामदेस्य प्रज्ञश्री नामदेस्य शिवारेड्डी नामदेस्य बारिणि मल्लारेड्डी नामदेस्य मोत्र कोडम्ब नामदेस्य सहकुटुंबस्य वशिष्ठ गोत्रोद्भवस्य प्रबल शिवराम नामदेस्य नवायम नामदेस्य गोपाल कृष्णपुत्र नामदेस्य सुवर्ण संध्या नामदेस्य गोपाल नामदेस्य हनुमत कुमार नामदेस्य वेंकट सुरेश कुमार नामदेस्य श्रीश नामदेस्य चिरंजीव अनिरुद्ध नामदेस्य वरलक्ष्मी हेमंत नामदेस्य मधुरिमा नामदेस्य सहकुटुंबस्य आत्रेय गोत्रोद्भवस्य नौत्रमणि महालक्ष्मी नामदेस्य वेंकट नाग गोपाल कृष्ण नामदेस्य राजेश नामदेस्य चिरंजीव श्रीहर्ष नामदेस्य आदित्य नामदेस्य सहकुटुंबस्य नाना गोत्रोद्भवस्य पुरिचर साम्राज्य नामदेस्य नरसिंहारेड्डी नामदेस्य चंद्रगढ़ नामदेस्य रामचंद्रारेड्डी नामदेस्य प्रणति नामदेस्य चंद्रशेखर नामदेस्य वसंत नामदेस्य सहकुटुंबस्य बलिचर गोत्रोद्भवस्य मंडा वेंकटरत्न नामदेस्य नरसिंहरा नामदेस्य लक्ष्मी नामदेस्य चिरंजीव दिव्य नामदेस्य रम्या नामदेस्य लावण्य नामदेस्य सहकुटुंबस्य परमगौड़ गोत्रोद्भवस्य बारिणि मनरेड्डी नामदेस्य अंशुलिमा नामदेस्य शैलारेड्डी नामदेस्य भव्य नामदेस्य सहकुटुंबस्य गोवर गोत्रोद्भवस्य पोरु सुब्बारेड्डी नामदेस्य विजयलक्ष्मी नामदेस्य चिरंजीव वेंकट साई हर्षित नामदेस्य वेंकट साई प्रणीत नामदेस्य सहकुटुंबस्य रामांजी गोत्रोद्भवस्य वैर श्रीनिवास नामदेस्य श्रीगत नामदेस्य चिरंजीव वैष्णवी नामदेस्य नवीन कुमार नामदेस्य सहकुटुंबस्य पुन्नम्म नामदेस्य सहकुटुंबस्य उल्ला गोत्रोद्भवस्य वेंकटेश्वरी नामदेस्य गोविंदम्म नामदेस्य नायकरेड्डी नामदेस्य रजनी नामदेस्य चिरंजीव लोकनाथ रेड्डी नामदेस्य देवांगरेड्डी नामदेस्य सहकुटुंबस्य अक्षत्र गोत्रोद्भवस्य उर्विनि वेंकय्य नामदेस्य श्रीनिवास नामदेस्य अनुराध नामदेस्य चिरंजीव नागेश्वर नामदेस्य निखिलेश नामदेस्य सहकुटुंबस्य अक्षत्र गोत्रोद्भवस्य उर्विनि वेंकटेश नामदेस्य श्रीश नामदेस्य चिरंजीव लास्य नामदेस्य पल्लवी नामदेस्य गुरु नामदेस्य अन्नपूर्णम नामदेस्य सहकुटुंबस्य वसुरेड्डी गोत्रोद्भवस्य येस्मिन् अभय नामदेस्य अंजम नामदेस्य अनुषा नामदेस्य मणिकंठ नामदेस्य सहकुटुंबस्य वसुरेड्डी गोत्रोद्भवस्य बोत्स वेंकटेश्वर नामदेस्य भयम नामदेस्य वेणुगोंडल नामदेस्य तन्मय नामदेस्य भुवनेश्वर नामदेस्य नागेंद्र बाबू नामदेस्य सहकुटुंबस्य इनपाड गोत्रोद्भवस्य उलुमुडी अशोक रेड्डी नामदेस्य लक्ष्मी नामदेस्य चिरंजीव नागगिरीश्वरेड्डी नामदेस्य देवी सहस्ररेड्डी नामदेस्य सहकुटुंबस्य पचनाड गोत्रोद्भवस्य चवल पोतराज नामदेस्य वेंकटरमण नामदेस्य चिरंजीव नागज्योति नामदेस्य सहकुटुंबस्य मार्कंडेय गोत्रोद्भवस्य कोल्ली वेंकटेश्वर नामदेस्य मणिलक्ष्मी नामदेस्य चिरंजीव शिवकुमार नामदेस्य कोमली कीर्ति नामदेस्य सहकुटुंबस्य विपद गोत्रोद्भवस्य येपुरी कृष्णमोहन नामदेस्य येपुरी सुरेश नामदेस्य सहकुटुंबस्य लक्ष्मीनेड गोत्रोद्भवस्य तिरुमलपल्ली सुब्बाराव नामदेस्य गौरव नामदेस्य कोंडम्म नामदेस्य सहकुटुंबस्य जननील गोत्रोद्भवस्य उच्चबाबु नामदेस्य पारंगम नामदेस्य अर्जुन नामदेस्य अशोकवर्धन नामदेस्य सहकुटुंबस्य अक्षत्र गोत्रोद्भवस्य उर्विनि वेंकटेश नामदेस्य भूलक्ष्मी नामदेस्य चिरंजीव अखिल नामदेस्य यशवंत नामदेस्य अर्जुन नामदेस्य सहकुटुंबस्य श्यामलपुरी गोत्रोद्भवस्य भंडार सुब्बయ్య नामदेस्य गोविंदम्म नामदेस्य
साईबाबा नामदेस्यः मल्लिका नामदेस्यः राजू नामदेस्यः प्रियांका नामदेस्यः सहकुटुम्बस्यः उल्लोटगोत्रोद्भवस्यः मुग्गु श्रीनिवास नामदेस्यः पद्मा नामदेस्यः वेंकट चंद्रशेखर नामदेस्यः सहकुटुम्बस्यः उपराळगोत्रोद्भवस्यः श्यामल आदिरेड्डी नामदेस्यः कुमारी नामदेस्यः वेंकटेश्वर नामदेस्यः पार्वती नामदेस्यः चिरंजीव लीलावती नामदेस्यः तन्विता नामदेस्यः नागिरेड्डी नामदेस्यः नागमल्लेश्वर नामदेस्यः नरसिरेड्डी नामदेस्यः सहकुटुम्बस्यः पसनेडगोत्रोद्भवस्यः तिरुमलपुरी रायल् नामदेस्यः कोडेश्वर नामदेस्यः कोट्टय नामदेस्यः रेणुका नामदेस्यः अखिलेश नामदेस्यः प्रणीत नामदेस्यः कोट्टय नामदेस्यः वेंकट नागमल्लेश्वर नामदेस्यः सहकुटुम्बस्यः विजयगोत्रोद्भवस्यः तलगोत्र अंकाळ नामदेस्यः अंजम नामदेस्यः श्रीनु नामदेस्यः सुभाष नामदेस्यः वेंकटेश्वर नामदेस्यः श्री लक्ष्मी वैष्णवी देवी नामदेस्यः नाग श्रीराम कृष्ण नामदेस्यः सहकुटुम्बस्यः नवगोळ गोत्रोद्भवस्यः पारिडी नारायण नामदेस्यः राजेश्वर नामदेस्यः ब्रह्मारेड्डी नामदेस्यः कल्पना नामदेस्यः चिरंजीव वेद संहित नामदेस्यः धरणिरेड्डी नामदेस्यः विष्णुवर्धन रेड्डी नामदेस्यः ईश्वरेड्डी नामदेस्यः सहकुटुम्बस्यः गुरुद्रोळ गोत्रोद्भवस्यः गोपिरेड्डी रमणारेड्डी नामदेस्यः अंजम नामदेस्यः नागिरेड्डी नामदेस्यः वेदारेड्डी नामदेस्यः रेणुका नामदेस्यः वरुणारेड्डी नामदेस्यः तुलसी नामदेस्यः सहकुटुम्बस्यः मुलगोळ गोत्रोद्भवस्यः पल्ले रमणम्म नामदेस्यः किरण कुमारी नामदेस्यः रमादेवी नामदेस्यः चिरंजीव मोक्षदारेड्डी नामदेस्यः निवेदिका रेड्डी नामदेस्यः सहकुटुम्बस्यः मुलगोळ गोत्रोद्भवस्यः पल्ले अग्गिरेड्डी नामदेस्यः सौजन्य नामदेस्यः चिरंजीव वेंकट आदित्य कुमार रेड्डी नामदेस्यः वेंकट अवधिका रेड्डी नामदेस्यः सहकुटुम्बस्यः परमगौळ गोत्रोद्भवस्यः पारिडी मन्यरेड्डी नामदेस्यः मन्यम नामदेस्यः माधव रेड्डी नामदेस्यः सहकुटुम्बस्यः पैडिपल्ली गोत्रोद्भवस्यः गोविंद सत्यबाबु नामदेस्यः रामलक्ष्मण नामदेस्यः चिरंजीव सत्य नामदेस्यः पवन नामदेस्यः वेंकायम नामदेस्यः सहकुटुम्बस्यः जरणील गोत्रोद्भवस्यः तिरुमलपुरी बण्णम्म नामदेस्यः हरिदास गोत्रोद्भवस्यः पालेपु सुब्बाराव नामदेस्यः लक्ष्मी काव्य नामदेस्यः कार्तिक नामदेस्यः माधुरी नामदेस्यः सहकुटुम्बस्यः मुडकोल गोत्रोद्भवस्यः पल्ले गोविंद रेड्डी नामदेस्यः विजयलक्ष्मी नामदेस्यः नरसिंहारेड्डी नामदेस्यः सवंती नामदेस्यः लावण्य नामदेस्यः गोविंद नामदेस्यः नीलवा नामदेस्यः नागिरेड्डी नामदेस्यः प्रवीण नामदेस्यः रंगराय रेड्डी नामदेस्यः चिरंजीव नव्यश्री नामदेस्यः भव्यश्री नामदेस्यः सहकुटुम्बस्यः विपुल गोत्रोद्भवस्यः चिरक लक्ष्मणरेड्डी नामदेस्यः कोडेश्वर नामदेस्यः नागार्जुन नामदेस्यः मुद्रण गोत्रोद्भवस्यः कैवारेड्डी नामदेस्यः सहकुटुम्बस्यः नानकल गोत्रोद्भवस्यः कर्रावल नागिरेड्डी नामदेस्यः लक्ष्मण नामदेस्यः राजमोहन रेड्डी नामदेस्यः सहकुटुम्बस्यः आरेगळ गोत्रोद्भवस्यः अन्य रामकृष्ण रेड्डी नामदेस्यः मौलिका नामदेस्यः चिरंजीव जयश्रीता नामदेस्यः सुधाकर रेड्डी नामदेस्यः जयलक्ष्मी नामदेस्यः सहकुटुम्बस्यः विजय गोत्रोद्भवस्यः तलगोत्र वेंकटकोटे नामदेस्यः मंगम्म नामदेस्यः वीरांजनेय नामदेस्यः भाग्यलक्ष्मी नामदेस्यः चिरंजीव मुरारी नामदेस्यः आद्य नामदेस्यः मल्लिकार्जुन नामदेस्यः सहकुटुम्बस्यः पौचकल गोत्रोद्भवस्यः पोलूरि पुलारा नामदेस्यः नागलक्ष्मी नामदेस्यः चंद्रशेखर नामदेस्यः अनुप्रियांक नामदेस्यः चिरंजीव अभ्यर्थ शंभुग नामदेस्यः वेंकट पवन कुमार नामदेस्यः सुकन्या नामदेस्यः सहकुटुम्बस्यः विद्रवड गोत्रोद्भवस्यः वेंकट वेंकटेश्वर नामदेस्यः वेंकट राम नामदेस्यः राजेश नामदेस्यः उदरगौड गोत्रोद्भवस्यः गरडी वेंकट मल्लिकार्जुन नामदेस्यः विजयलक्ष्मी नामदेस्यः वेंकट गुरुनाथ नामदेस्यः राधिका नामदेस्यः सहकुटुम्बस्यः नारायण गोत्रोद्भवस्यः परशुराम गोडेश्वर नामदेस्यः नागलक्ष्मी नामदेस्यः सरला नामदेस्यः कौसल्य नामदेस्यः प्रवेग नामदेस्यः वेंकम नामदेस्यः सहकुटुम्बस्यः गंधोडी गोत्रोद्भवस्यः कोंगा लक्ष्मी नामदेस्यः कोंगा वेंकटेश्वर नामदेस्यः रमण नामदेस्यः चिरंजीव भवानी नामदेस्यः तिलोकेश्वर नामदेस्यः वैष्णवी नामदेस्यः सहकुटुम्बस्यः गंधोडी गोत्रोद्भवस्यः रामाराव नामदेस्यः आदिलक्ष्मी नामदेस्यः चिरंजीव विनय नामदेस्यः आराध्य नामदेस्यः सहकुटुम्बस्यः चिरावल गोत्रोद्भवस्यः सोमन रवींद्र रेड्डी नामदेस्यः शांतिप्रिय नामदेस्यः वेंकट नागलक्ष्मी नामदेस्यः महेश रेड्डी नामदेस्यः सहकुटुम्बस्यः निनिगळ गोत्रोद्भवस्यः नगिरी श्रीनु नामदेस्यः लक्ष्मण नामदेस्यः चिरंजीव नागपवन नामदेस्यः सहकुटुम्बस्यः युगावत गोत्रोद्भवस्यः मुख्य रामुलु नायक नामदेस्यः जुला भाई नामदेस्यः श्रीराम नायक नामदेस्यः साई नायक भाई नामदेस्यः सहकुटुम्बस्यः नक्षत्र गोत्रोद्भवस्यः उर्विड नागय नामदेस्यः पवन नामदेस्यः सतीश नामदेस्यः अशोक नामदेस्यः सहकुटुम्बस्यः शिवगल गोत्रोद्भवस्यः चिंता श्रीनिवास रेड्डी नामदेस्यः नागमणि नामदेस्यः चिरंजीव राजशेखर रेड्डी नामदेस्यः करुणाकर नामदेस्यः सहकुटुम्बस्यः आरगळ गोत्रोद्भवस्यः अन्न पदवेंकट नामदेस्यः शिवलक्ष्मी नामदेस्यः लिंगारेड्डी नामदेस्यः सुनीता नामदेस्यः चिरंजीव अश्विक नामदेस्यः दीक्षित नामदेस्यः अन्य ईश्वरम नामदेस्यः सहकुटुम्बस्यः प्रविडिकुल गोत्रोद्भवस्यः गंगिशेट्टी नासरत्न नामदेस्यः नागलक्ष्मी नामदेस्यः रामलिंगेश्वर नामदेस्यः श्रीलक्ष्मी नामदेस्यः चिरंजीव ऋतुका नामदेस्यः हरिहरन नामदेस्यः सहकुटुम्बस्यः
श्रावणगोत्रोद्भवस्य सोमवल्लरेड्डिनामधेयस्य पेरम्मनामधेयस्य गोपिरेड्डिनामधेयस्य सककुटुम्बस्य नगरगोत्रोद्भवस्य वेन्नपूष वेंकटेड्डिनामधेयस्य सुजातनामधेयस्य समर्थिनामधेयस्य चन्नगेश्वरनामधेयस्य सककुटुम्बस्य पट्टेलगोत्रोद्भवस्य कटारचनकोटेश्वरनामधेयस्य सैलम्मनामधेयस्य नागराजनामधेयस्य नागमल्लिकार्जुननामधेयस्य सककुटुम्बस्य पुलिगोळगोत्रोद्भवस्य मुलगोत्रोद्भवस्य पल्ले पुनरेड्डिनामधेयस्य कोण्डारेड्डिनामधेयस्य अंकमनामधेयस्य पुलिगोळगोत्रोद्भवस्य अखिलनामधेयस्य चिरंजीव दुर्गा मैत्री रेड्डिनामधेयस्य त्रिविक्रमरेड्डिनामधेयस्य सागरकुटुम्बस्य येरुवाकगोत्रोद्भवस्य यक्कंटि सुब्बारेड्डिनामधेयस्य रामलम्मनामधेयस्य सत्यनारायणनामधेयस्य श्रावणनामधेयस्य चिरंजीव हर्षवर्धनरेड्डिनामधेयस्य कैवल्यामृतवर्षिनामधेयस्य सागरकुटुम्बस्य श्रावणगोत्रोद्भवस्य शेषमनामधेयस्य सोमलपुल्लारेड्डिनामधेयस्य पूर्णनामधेयस्य प्रसन्ननामधेयस्य सागरकुटुम्बस्य स्थानिकगोत्रोद्भवस्य चाविडि वेंकटरामय्यनामधेयस्य गंगामनामधेयस्य चिरंजीव वेंकटकृष्णनामधेयस्य नरसिंहनामधेयस्य वेंकटेश्वरनामधेयस्य विजयराणीनामधेयस्य हर्षवर्धननामधेयस्य सागरकुटुम्बस्य पस्पेडिगोत्रोद्भवस्य बत्व वेंकटेश्वरनामधेयस्य सीतम्मनामधेयस्य सागरकुटुम्बस्य उरुविडि गोविंदनामधेयस्य नक्षत्रगोत्रोद्भवस्य उरुविडि गोविंदनामधेयस्य वेंकटशेषम्मनामधेयस्य वेंकटप्रसादनामधेयस्य भाग्यलक्ष्मीनामधेयस्य मणिकुमारनामधेयस्य सागरकुटुम्बस्य पापट्लगोत्रोद्भवस्य गोंगडि गोविंदरेड्डिनामधेयस्य अनितानामधेयस्य वेंकटसुरेन्द्ररेड्डिनामधेयस्य सहकुटुम्बस्य तांत्रिकगोत्रोद्भवस्य काकलनारायणरेड्डिनामधेयस्य रमादेवीनामधेयस्य पाविरेड्डिनामधेयस्य महेन्द्ररेड्डिनामधेयस्य सहकुटुम्बस्य गोदगोळगोत्रोद्भवस्य सिद्धिनारायणरेड्डिनामधेयस्य सौरमनामधेयस्य विजयभास्कररेड्डिनामधेयस्य स्वादिनामधेयस्य चिरंजीव अयंशरेड्डिनामधेयस्य परमगोळगोत्रोद्भवस्य बारेड्डि नागिरेड्डिनामधेयस्य कोडेश्वरमनामधेयस्य वीरारेड्डिनामधेयस्य अनितानामधेयस्य त्रिविक्रमरेड्डिनामधेयस्य हर्षरेड्डिनामधेयस्य सहकुटुम्बस्य कोलारगोत्रोद्भवस्य बालिरेड्डि येडुगोंडनामधेयस्य अंजमनामधेयस्य आंजनेयनामधेयस्य भारतीनामधेयस्य चिरंजीव अमूल्यनामधेयस्य अनुनामधेयस्य श्री नागमणिकण्ठनामधेयस्य सहकुटुम्बस्य बसवरेड्डिगोत्रोद्भवस्य यस्मिन हनुमायम्मनामधेयस्य नागराजनामधेयस्य साईलक्ष्मीनामधेयस्य चिरंजीव श्री हारिकनामधेयस्य तेजस्वीनामधेयस्य शिवयनामधेयस्य सुंदरमणिनामधेयस्य चिरंजीव भार्गवकीर्तिनामधेयस्य गौतम अक्षयनामधेयस्य सहकुटुम्बस्य पुट्नोळगोत्रोद्भवस्य मोत्र नागेश्वरनामधेयस्य मंगमनामधेयस्य जननीलगोत्रोद्भवस्य अंजमनामधेयस्य इंदुर वेंकटेश्वरनामधेयस्य रामांजमनामधेयस्य अशोकनामधेयस्य सहकुटुम्बस्य येरुवाकगोत्रोद्भवस्य यक्कंटि रामसुब्बारेड्डिनामधेयस्य विजयम्मनामधेयस्य प्रवीण कुमारेड्डिनामधेयस्य पावनिनामधेयस्य चिरंजीव अविनाशरेड्डिनामधेयस्य पणितश्रीनामधेयस्य सहकुटुम्बस्य मुद्राळगोत्रोद्भवस्य पुत्तूरु चन्नकेश्वरनामधेयस्य साई अमूल्यनामधेयस्य प्रिंसिदारेड्डिनामधेयस्य दर्शितारेड्डिनामधेयस्य आदिलक्ष्मीनामधेयस्य सहकुटुम्बस्य क्षेमः स्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्यादि अभिवृद्ध्यर्थं धर्मार्थ काम्य मोक्ष त्रिविध पुरुषार्थ फलसिद्ध्यर्थं वृत्ति विद्या व्यापार पाणिपण्ड पशुसंपद व्यवसाय अभिवृद्धि सिद्ध्यर्थं धनधान्य समृद्ध्यर्थं धनकनक वस्तु वाहनादि अभिवृद्धि सिद्ध्यर्थः संपूर्णादि आरोग्य अनुग्रहार्थ प्राप्त्यर्थं श्री गौरी शंकर देवता नमः श्री गौरी शंकर देवता अनुग्रहार्थ प्राप्त्यर्थः नाना गोत्रोद्भवस्य रेमिडिचल्ल भक्तजन सकल गोत्रोद्भवस्य नाना नामधेयस्य रेमिडिचल्ल ग्राम क्षेम स्थैर्य धैर्य विजय अभय आरोग्य ऐश्वर्यादि अभिवृद्ध्यर्थः वृत्ति विद्या व्यापार पाणिपण्ड पशुसंपद व्यवसाय अभिवृद्धि सिद्ध्यर्थः धनधान्य समृद्ध्यार्थं धनकनक वस्तु वाहनादि अभिवृद्धि सिद्ध्यर्थः श्री गंगा गौरी शंकर देवता अनुग्रहार्थ प्राप्त्यर्थं गोनारगोत्रोद्भवस्य बालिरेड्डि पापरावनामधेयस्य तपोपत्नी समेतस्य अनुषानामधेयस्य शैलजानामधेयस्य गायत्रीनामधेयस्य शिवमणिकण्ठनामधेयस्य
ఏడుగొండనామదేశ్య అంజమ్మనామదేశ్య రమణనామదేశ్య సహకుటుంబస్య శ్రీరామగోత్రోద్భవస్య సోమరపుగారినామదేశ్య ఉపపత్ని సమేతస్య త్రివేణీనామదేశ్య శివజ్యోతినామదేశ్య వెంకటరేణుకనామదేశ్య సహకుటుంబస్య పసిరెడ్డి గోత్రోద్భవస్య పసిరెడ్డి వెంకటేశ్వరనామదేశ్య ద్రౌపది సమేతస్య సామ్రాజ్యనామదేశ్య వెంకయ్యనామదేశ్య ద్రౌపది సమేతస్య అశ్విని కుమారనామదేశ్య లక్ష్మీ వెంకట అక్షయ్ కుమార్ నామదేశ్య భువనలక్ష్మీ సాహిత్యనామదేశ్య సహకుటుంబస్య అక్షంద్రగోత్రోద్భవస్య ఊరివెంకట వెంకటరామనామదేశ్య ద్రౌపది సమేతస్య ధ్రువమనామదేశ్య వెంకటేష్ నామదేశ్య మహేష్ నామదేశ్య వెంకట సాయి నామదేశ్య సహకుటుంబస్య సుబ్బయ్య నామదేశ్య నాగమ్మ నామదేశ్య సహకుటుంబస్య అక్షంద్రగోత్రోద్భవస్య ఊరివెండి పెద్ద వెంకటరామయ్య నామదేశ్య ద్రౌపది సమేతస్య విజయలక్ష్మి నామదేశ్య శివకృష్ణ నామదేశ్య రామాంజనేయ నామదేశ్య సహకుటుంబస్య అయ్యా అభిషేకం ఒక 10 నిమిషాల్లో ప్రారంభం చేస్తాను ఉండొచ్చు.